पहला प्रश्न, मैत्री केन वर्धते, सुवचनेन मैत्री वर्धते, सुवचनेन कः वर्धते, सुवचनेन मैत्री वर्धते। अगला है गुणः केन वर्धते, गुणः विनयेन वर्धते। अगला विनयेन कः वर्धते, विनयेन गुणः वर्धते। दानेन किं वर्धते, दानेन कीर्तिः वर्धते, कीर्तिः केन वर्धते, दानेन कीर्तिः वर्धते। उद्यमेन कः वर्धते, उद्यमेन श्री वर्धते। तपः केन वर्धते, तपः क्षमया वर्धते, क्षमया कः वर्धते, क्षमया तपः वर्धते। पूर्ववायुना किं वर्धते, पूर्ववायुना जलदः वर्धते। उपेक्षया किं वर्धते, उपेक्षया रिपुः वर्धते। नीच संज्ञेन का वर्धते, नीच संज्ञेन दुश्शीलता वर्धते। समुद्रः केन वर्धते, समुद्रः इंदुदर्शनेन वर्धते। कुटुम्बकलहेन किं वर्धते, कुटुम्बकलहेन दुःखं वर्धते। रोगः केन वर्धते, रोगः अपथ्येन वर्धते। दुःखं केन वर्धते, कुटुम्बकलहेन दुःखं वर्धते। असंतोषेण का वर्धते, असंतोषेण तृष्णा वर्धते। तृष्णा केन वर्धते, तृष्णा असंतोषेण वर्धते। विश्वासः केन वर्धते, सदाचारेण कः वर्धते। उत्तर, विश्वासः सदाचारेण वर्धते। औदार्येण किं वर्धते, विद्या केन वर्धते, विद्या अभ्यासेन वर्धते। अभ्यासेन किं वर्धते, अभ्यासेन विद्या वर्धते। मित्रदर्शनेन किं वर्धते, मित्रदर्शनेन आह्लादो वर्धते। नीच संज्ञेन का वर्धते, नीच संज्ञेन दुश्शीलता वर्धते। समुद्रः केन वर्धते, समुद्रः इंदुदर्शनेन वर्धते। सत्येन कः वर्धते, सत्येन धर्मः वर्धते। धर्मः केन वर्धते, धर्मः सत्येन वर्धते। दुर्व्यसनेन किं वर्धते, दुर्व्यसनेन कलह वर्धते। कलह केन वर्धते, कलह दुर्व्यसनेन वर्धते। इंदुदर्शनेन कः वर्धते, इंदुदर्शनेन समुद्रः वर्धते। विनयेन कः वर्धते, विनयेन गुणः वर्धते। वैश्वानरः केन वर्धते, वैश्वानरः तृणेन वर्धते। तृणैः का वर्धते, तृणैः वैश्वानरः वर्धते। लोभः केन वर्धते, लोभः लाभेन वर्धते। पुत्रदर्शनेन कः वर्धते, पुत्रदर्शनेन हर्षः वर्धते। दारिद्र्यं केन वर्धते, दारिद्र्यं अशौचेन वर्धते। शत्रुः कथं वर्धते, उपेक्षया शत्रुः वर्धते। रिपुः केन वर्धते, रिपुः उपेक्षया वर्धते।